ॐ नमः श्रिवाय नमः श्रिवाय ॐ नमस्ते अस्तु विश्वेश्वराय महादेवाय त्रयं बगायत्रिपुरान्तकायत्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः श्रीकामाक्षिपरदेवताय नमः श्रीचन्द्रमौलीश्वरस्वामिने ॐ नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः श्रीचन्द्रमौलीश्वरस्वामिने नमो नमः श्रीकामाक्षीपरदेवताय नमः क्षीरस्नानं श्री समर्पयामि नमः ॐ नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ ईशानस्सर्वविद्यानाम् ईश्वरस्सर्वभूतानां ब्रह्माधिपतिब्रह्मणोऽधिपतिब्रह्मा शिवो मे अस्तु शिवो नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदा सदाशिवाय श्रीमन्महादेवाय नमः हरिद्राचूर्णाभिषेकं समर्पयामि नमः श्रीचन्द्रमौळीश्वरस्वामिने नमः श्रीकामाक्षी परदेवतायै नमो नमः हरिद्रास्नानं समर्पयामि नमः ॐ नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः परदेवताये नमो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणी नमोऽस्तु ते चन्दनाभिषेकान् समर्पये ॐ ईशानस्सर्वविद्यानाम् सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ वामदेवाय नमो ओ ज्येष्ठाय नमः श्रेष्ठाय नमः कालाय नमो कलविकर्णाय नमो बलाय नमो बलविकरणाय नमो सर्वभूतगमनाय मनोन्मनाय नमः पञ्चामृतस्नानं समर्पयामि नमः समेत श्रीकामाक्षिसमेतचन्द्रमौळीश्वराय नमः अघोरे एभ्यो सघोरे एभ्यो घोरघोरतरेभ्यः सर्वे एभ्यो सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि षण्णो षण्णुकप्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नोरुद्रप्रचोदयात् सर्वदेवतास्वरूपाय श्रीपरमेश्वराय नमो नमः पञ्चामृतस्नानं समर्पयामि नमः शिवाय परमेश्वराय शशिशेखराय नो शिवाय परमेश्वराय शशिशेखराय नमो भवाय गुणशम्भवाय शिवताण्डवाय नमो भवाय गुणशम्भवाय शिवताण्डवाय नमवो शिवाय परमेश्वराय शशिशेखराय नमभो